उषा धवला या शुभ्रवस्त्रावृता या वीणा वरदण्डमण्डितकरा या श्वेत पद्मासना या ब्रह्माच्युत शंकर प्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। ओम शांति शांति शांति। धन्यवादाः। धन्यवादाः। व्याख्यातारम् उद्दिश्य कानिचन परिचयवाक्यानि वदामि। डॉक्टर मुदिगोंड अमरनाथ शर्मा महोदयाः आबाल्यात् तत्र वेम्लवाड श्री राजराजेश्वर संस्कृत कलाशालायां डिग्री शास्त्रिपर्यन्तम् अधीतवन्तः। एवं ततः MA MPhil उस्मानिया विश्वविद्यालये कृतवन्तः। एवं अनन्तरं राष्ट्रीय संस्कृत विद्यापीठे शैवागम अंतर्गत चंद्रज्ञान आगमः इत्यंशम् उररीकृत्य विद्यावारिधिं PhD प्राप्तवन्तः। एवं इदानीं सरदार पटेल डिग्री कलाशालायां प्रांशुपाल रूपेण कार्यं कुर्वन्तः सन्ति एते महाशयाः। एवं तत्र शैव महापीठात् एका मासपत्रिका आगच्छति, तस्याः मासपत्रिकायाः सम्पादकरूपेणापि कार्यं कुर्वन्तः सन्ति। एवमेव तत्र न केवलं संस्कृतभाषा प्रचारविषये अपि च आध्यात्मिक विषय प्रचारविषये च एते महाशयाः अत्यन्त कृतपरिश्रमाः वर्तन्ते। एवं मा टीवीलो शिवगीता प्रवचनं, शिवगीता विषये प्रवचनानि मा टीवी मध्ये, एवं अमरवाण्याम् तत्र प्रसङ्गपाठाः, एवं श्रौतशैवम् इत्यादि विषयेषु अनेकत्र तत्र उपन्यासान् व्याख्यानानि कृतवन्तः। एवमेव राष्ट्रीय अंतरराष्ट्रीय संगोष्ठी राष्ट्रीय अंतरराष्ट्रीय संगोष्ठीषु शोधपत्राण्यपि समर्पितवन्तः। एवमेव तत्र मुत्यंपेट गौरीशंकर इति कश्चन कविः द्वौ मिलित्वा 42 अष्टावधानानि कृतवन्तः एते महानुभावाः। एवमेव एतैः अनेके ग्रन्थाः रचिताः सन्ति। महाकाली सुप्रभातं, श्री रामचंद्र स्वामी सुप्रभातं, श्री चामुंडेश्वरी सुप्रभातं, स्तोत्रं, सद्गुर शिवानंदाष्टकम्, एवं श्रौतशैव गणार्चना, नोरी नरसिंहोदाहरणं, शिरीष समीरं, मंदाक्रांता वृत्तंलो विश्वेश्वर शतकं, शिवकल्याणोत्सव प्रकरणं, यक्ष प्रश्नाः एते ग्रन्थाः सन्ति। एवमेव तत्र अनेके पुरस्काराः एतैः महाशयैः गृहीताः सन्ति। महामहोपाध्याय श्रीभाष्यं विजयसारथिगारी सर्ववैदिक संस्थानेन पंडित पुरस्कारः 2018 तमे वर्षे स्वीकृतवन्तः। एवमेव अभिनव पोतन वानमामलै वरदाचार्य स्मारक अवधान पुरस्कारः 2022 तमे वर्षे गृहीतवन्तः। एवं जगद्गुरु शंकराचार्य महासंस्थान पुष्पगिरि पीठान आस्थान पंडित रूपेणापि तत्र कार्यं कुर्वन्तः सन्ति। एवं एतादृश संस्कृत एवं वैदिक कार्याचरण तत्पराः श्रीमन्तः अमरनाथ शर्मा महोदयाः अष्टावधानिनः एतेभ्यः पुनरेकवारं स्वागतं व्याहरन् व्याख्यानात् पूर्वम् अध्यक्ष भाषणं कर्तुम् आचार्य के नीलकंठ महोदयान् प्रार्थये। धन्यवादाः संतोष शर्मन्। हरिः ओम्। श्री गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं
नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शान्ति शान्ति शान्तिः। वेद विज्ञान शतव्याख्यान सुममालिकायाम् अस्याम् अद्य अस्माकं सुहृद्वरस्य डॉक्टर मुदिगुंड अमरनाथ शर्मणः व्याख्यानम् अस्ति इति कृत्वा वयम् अत्यन्तम् आनन्दं प्राप्नुमः। रामाय दण्डकारण्ये पार्वतीपतिना पुरा या प्रोक्ता शिवगीताख्या गुह्यात् गुह्यतमापि सा इति शिवगीतायाः प्राशस्त्यं दृश्यते वाङ्मये। शिवगीतायां मन्ये प्रायः 16 अध्यायाः सन्ति। तत्र शिवभक्तिनिरूपणं, वैराग्योपदेशं, विरजादीक्षानिरूपणं, ततः विश्वरूपदर्शनम् इति अपि दृष्टम् अस्माभिः। तत्र विश्वरूपदर्शनम् इति भगवद्गीतायां यथा भगवान् श्रीकृष्णः अर्जुनाय स्वं विश्वरूपम् अदर्शयत्, तथा अत्र भगवान् परमशिवः पुनः भगवन्तं श्रीरामचन्द्रं प्रति स्वं विश्वरूपं दर्शयति। अहो आश्चर्यम्! दांట్లో భగవద్గీతలో ఏ విధంగానైతే శ్రీకృష్ణ పరమాత్మ మత్తః పరతరం నాన్యత్ యత్ కించిదస్తి ధనంజయ అని ఎలా చెబుతాడో, అట్లా ఇక్కడ కూడా ఈ శివగీతలో కూడా మత్తో నాన్యోస్తి కశ్చన అని పరమశివుడు సాక్షాత్ పరమాత్మావతారమైన శ్రీరామచంద్రుడికి చెప్పడం కనబడుతూ ఉంటుంది. చాలా చక్కటి భగవద్గీతలో ఏ ఏ విశేషాలు ఉన్నాయో ఆ విశేషాల కంటే కొంచెం భిన్నంగా దీంట్లో విశేషాలు కనబడతాయి. వాటన్నింటి గురించి మనకి చెప్పడం కోసం ముఖ్యంగా अस्माभिः गते सप्ताहे श्रीमद् रामायणे वैज्ञानिकांशाः इति पीटीजी रंगाचार्यवर्यैः उक्तं भाषणं श्रुतं, व्याख्यानं श्रुतम्। अद्य शिवगीतायां स्थितान् वैज्ञानिकान् अंशान् उद्दिश्य अस्मान् सर्वान् उद्बोधयितुं सिद्धः वर्तते अस्माकं सुहृन्मणिः अमरनाथ शर्मा। तत्र उपोद्घाते उक्तवान् अस्माकं सन्तोष जोशी, अयम् अमरनाथ शर्मा इदानीं सरदार पटेल कलाशाला इति बहु प्रसिद्धा कलाशाला वर्तते सिकंदराबाद प्रान्ते, पद्मारावनगर प्रान्ते। तस्याः कलाशालायाः प्रांशुपालः वर्तते, अष्टावधानी अस्ति, महान् कविः अपि अस्ति। एतादृशः अस्मत् सुहृन्मणिः अत्र अस्माकं प्रार्थनाम् अङ्गीकृत्य उद्बोधयितुं सिद्धः वर्तते। अहम् अधिकं न वच्मि। सुहृन्मणे अमरनाथ शर्मन् स्वागतम्, अस्मान् पावयतु भवतां वचोभिः। अमरनाथ शर्मा शृणोति? अनम्यूट कुर्वन्तु। अनम्यूट अमरनाथ शर्मा अनम्यूट। अनम्यूट। यस्, अधुना समीचीनमस्ति वा? अस्ति, यस्, सम्यक् शृणुमः। अपार करुणोपेतं सद्गुरुं सर्वतोमुखं कैलासवासिनं वन्दे कैलासवासिनं देवं शिवानन्दमुपास्महे। विघ्नेश विधिमार्ताण्ड चंद्रेन्द्रोपेन्द्रवन्दिता नमो गणपते तुभ्यं ब्रह्मणां ब्रह्मणस्पते
వేదమయీం నాదమయీం బిందుమయీం పరపదోద్యదిందుమయీం మంత్రమయీం తంత్రమయీం ప్రకృతిమయీం నౌమి విశ్వవికృతిమయీం నమాంసి భూయాంసి వేద విజ్ఞాన శతవ్యాఖ్యాన సుమమాలికాయాం మహ్యం శివగీతాం అధికృత్య భాషణం కర్తుం అవకాశప్రదాతॄణాం గురుతుల్యానాం ఆచార్య నీలకంఠం మహాభాగానాం నమాంసి భూయాంసి సంస్కృత పరిషతి కర్మకర్తృభ్యః సర్వేభ్యః సర్వాభ్యశ్చ సాదరం సప్రశ్రయం నమాంసి భూయాంసి. ప్రథమతః తెలంగాణ రాజ్యస్థ సంస్కృత పరిషత్ సురభారతి సేవనాం కర్తుం సంసిద్ధः अस्ति. సంస్కృత పరిషదం ఉద్దిశ్య పరిషత్ కృత సంస్కృత సేవాం ఉద్దిశ్య ప్రథమతః శ్లోకమేకముక్త్వా అనంతరం శివగీతామధికృత్య భాషణం కరిష్యామి. కావ్యాధ్యాపన కావ్యలేఖన సభా సంస్థాపనాచాలనైః కావ్యాధ్యాపన కావ్యలేఖన సభా సంస్థాపనాచాలనైః శాస్త్రాన్వేషణ శాస్త్రబోధన మహాశాస్త్రాది సంశోధనైః శాస్త్రాన్వేషణ శాస్త్రబోధన మహాశాస్త్రాది సంశోధనైః ఏ ఖ్యాతిం పరమాంగతాః భువి సదా శాస్త్రార్థ సచ్చింతనైః తాన్ వందే సురభారతీయ పరిషత్ కార్యోత్సుకాన్ పండితాన్. విహిత పరిషదా సేవా ముదా నిత్యం విధీయతే సంస్కారమయీ ఏషా రాజతాచ్చ విధిః సదా. ఏవముక్త్వా అనంతరం శివగీతాయాం వైజ్ఞానిక అంశాः సంస్కృత సాహిత్యే విద్యమానేషు వివిధ పురాణేషు అపి చ మహాభారతే విశ్వకళ్యాణాయ వివిధానాం గీతానాం రచనా దృశ్యతే. గీతా నామ వాక్ ఇత్యర్థః అథవా గానం కృత ఇత్యపి వక్తుం శక్యతే. ఏతాః గీతాః ప్రాయశః ప్రశ్నోత్తరరూపేణ అథవా స్తుతిరూపాः వా పరిదృశ్యంతే. ప్రథమతః గీతాశబ్దశ్రవణానంతరం సర్వేషాం మస్తకే భగవద్గీతైవ విరాజతే. కింటు సంస్కృత సాహిత్యే శతాధికగీతాः సంతి. తాసు భగవద్గీత సుప్రసిద్ధా సర్వైః ఆరాధిత. తథైవ శివగీతాపి ఏకా అస్తి. ఇయం గీతా భగవతా శంకరేణ శ్రీరామాయ ఉపదిష్టా. భగవద్గీతేవ అస్యామపి 18 అధ్యాయాः సంతి. కింటు సర్వైః న జ్ఞాయతే ఏషా గీతా అస్తి. భక్తి నిరూపణ యోగ ప్రభృతి జపలక్షణ యోగ పర్యంతాః 18 యోగాः దృశ్యంతే. ఇయం శివగీత 18 పురాణాంతర్గత పద్మపురాణే ఉత్తరఖండే దృశ్యతే. కింటు అస్యాః గీతాయాः కాలనిర్ణయ అభిప్రాయ భేదాः సంతి. భగవద్గీతాయాः ప్రాగేవ శివగీతా ప్రాదుర్భూతేతి కేచన. కృష్ణావతారాత్ పూర్వమేవ రామావతారः దృశ్యతే. త్రేతాయుగే
रामावतारः पश्चात् द्वापरयुगे कृष्णावतारः जगद्विदितः एव। तस्मात् श्रीरामाय दण्डकारण्ये प्रतिबोधिता भगवता शिवेन इयं गीता अनेन ज्ञायते शिवगीतेव प्राक् इति। किन्तु संस्कृत साहित्य प्रमाणेन भगवद्गीता एव प्रागिति ज्ञायते। भगवता व्यासमुनिना प्रथमं महाभारतं विरचितं, पश्चात् 18 पुराणानि विरचितानि। अपि च पुराणेषु मौर्यवंशवर्णनम्, आन्ध्रनृपतीनां वर्णनं, गुप्तकाले स्थितानां महीपतीनां च उल्लेखः दृश्यते। पुराणरचना वैदिककाले एव आसीदिति, सा च ईश्वरीय पंचमशतके समाप्तिमगादिति ज्ञायते। किन्तु गोपथशतब्राह्मणे बृहदारण्यके च पुराणानां समर्थनं दृश्यते। शंकराचार्यः कुमारैलभट्टिश्च पुराणानि उद्धृतवन्तौ। हर्षचरिते अपि च बाणभट्टः पुराणेषु विष्णुपुराणे मौर्यवंशस्य विवरणं, मत्स्यपुराणे आन्ध्रनृपतीनां विषयः, वायुपुराणे गुप्तनृपतीनां च उल्लेखः, पद्मपुराणे ऋष्यशृङ्गस्य वर्णनं दृश्यते। एतावता ईशवीयशतकात् 600 पूर्वतनकाले पुराणानाम् अस्तित्वम् आसीदिति, गुप्तकालपर्यन्तं तेषां वर्तमानरूपम् उपपन्नम् आसीदिति ज्ञायते। बाणः ईशवीय 7म शतके कादम्बरी हर्षचरित्रादिषु पौराणिकानां विषयः वायुपुराणप्रसिद्धिम् उद्दिश्य अकथयत्। एवं जनेभ्यः पौराणिकाः पुराणप्रवचनं कुर्वन्तीति, पुराणश्रवणं पठनं च कुर्वन्तीति ज्ञायते। कादम्बरी ग्रन्थ आधारेण पुराणेषु महाभारत आख्यानानि दृश्यन्ते मैक्डेनोल् महाशयेन निर्णीतम्। अपि च पाजिटर् महोदयः पुराणग्रन्थाध्ययनं कुर्वन् प्रधानानि पुराणानि सर्वाणि क्रीस्तु शकारम्भे लिखितानि कथयत्। अपि च कन्यालाल पोद्दार् अभिप्रायानुसारेण मूलपुराण विद्या वेदकाले एव आसीदिति, पश्चात् क्रिस्तोः शकं 400 प्रभृति रचना समारब्धा इति ज्ञायते। अपि च महाभारत रचनानन्तरमेव पुराणरचना दृश्यतेति विंटर्निट्स् महाशयेन प्रतिपादितम्। पुराणानि अनुसृत्य युधिष्ठिर चंद्रगुप्तयोर्मध्ये 36 वंशीयाः नृपतयः दिवंगताः। तस्मात् कारणात् क्रिस्तोः पूर्वमेव 1200-1100 मध्यकाले व्यासभगवान् महाभारतं व्यरचयत् इति विंटर्निट्स् अभिप्रायः। एतावता पुराणरचनायाः प्रागेव महाभारतरचनेति सुस्पष्टः। तस्मात् महाभारतान्तर्गता भगवद्गीतेव प्रागिति पुनः सुस्पष्टा। तस्मात् कारणात् शिवगीतायाः प्रागेव भगवद्गीता। अस्यां शिवगीतायां 18 अध्यायेषु भक्ति निरूपण, वैराग्य, विरजा दीक्षालक्षण, शिव प्रादुर्भाव, राम वरप्रदान, विभूति, विश्वरूप संदर्शन, गर्भोत्पत्ति कथन, शरीर निरूपण, जीव स्वरूप निरूपण,
परलोकगति निरूपण उपासना विधि मोक्ष पंचकोश निराकरण भक्ति मोक्षाधिकार पूजा विधान जपलक्षणाख्याः अष्टादश योगाः सन्ति। अस्यां शिवगीतायाम् अष्टोत्तर सप्तत्युत्तर सप्तशत श्लोकाः सन्ति 778। विविध विनूत्न विषयाः अस्यां सन्ति। तस्मात् श्रीयुतो अस्माकं देशः भारतः। अयं देशः उत्तमत्वेन सर्वपुराणेषु उपवर्णितः। जीवलोकस्य आधारभूतो आध्यात्मिककेन्द्रश्च भवति। अयमेव विषयः श्रीविष्णुपुराणे अस्माकं दरीदृश्यते। साक्षात् भगवानपि स्वकृपाबलात् मानवरूपं लब्ध्वा अत्रस्थैः नरपशुभिः क्रीडति, हसति, पठति, हरति, तिष्ठति, तथैव धार्मिकादिविषयाः उपदिशति। अस्मिन् विषये महच्चित्रमिव दृश्यते। पुराणेषु विश्वकल्याणाय विविधाः गीताः परिदृश्यन्ते। गीता नाम वाक् इति, अपि च गानं कृतम् इत्यर्थः। पुराणस्थाः इमाः गीताः प्रायशः प्रश्नोत्तररूपेण अथवा स्तुतिरूपाः वा दरीदृश्यन्ते। गीकारं त्यागरूपं स्यात् तत्त्वबोधं तकारकं गीतावाक्यमिदं तत्त्वं ध्येयं सर्वमुमुक्षुभिः इत्यादिना त्याग तत्त्वबोधक विषयाः ज्ञानबोधक विषयाश्च अपि च विषयाः पुराणेषु उपलभ्यन्ते। एताः गीताः शिव विष्णु देवी संबंधिन्यः दृश्यन्ते। विविधाः गीताः श्री महाभारते भागवते अन्येषु पुराणेषु प्रसिद्धाश्च अप्रसिद्धाश्च वर्तन्ते। तासु गीतासु भगवद्गीता, शिवगीता, ईश्वरगीता, रुद्रगीता, वसिष्ठगीता, गोपीगीता, भ्रमरगीता, उद्भवगीता, गणेशगीता, अष्टावक्रगीता, अनुगीता, ब्रह्मगीता, हनुमद्गीता, हंसगीता, भिक्षुकगीता, अपि च कपिलगीता, पराशरगीता, हरितगीता, श्रीरामगीता, उत्तरगीता, पांडवगीता इत्यादयः गीताशब्देन प्रकाशिताः मधुर रचनाभूयिष्ठाः दृश्यन्ते। किन्तु अस्माकम् अधुना अस्यां शिवगीतायाम् अपि च प्रधानविषयः कः? अत्र शिवगीतायां यथा गरुडपुराणे उक्त गर्भोत्पत्तिकथनविषयः, शरीरनिरूपणविषयः, जीवस्वरूपनिरूपणविषयः इत्यादयः गरुडपुराणे दृश्यन्ते। अत्र शिवगीतायामपि प्रथमाध्याये पुराणेषु सर्वत्र सर्वाः कथाः सूतमहर्षेः कथनं, शौनकादिमहर्षिणा श्रवणं दृश्यते। अस्यां शिवगीतायां प्रथमतः भक्तिनिरूपणयोगः एवं दृश्यते। अस्यां शिवगीतायां प्रथम अध्याये भक्तिनिरूपणयोगं ब्रवीति। अथातः संप्रवक्ष्यामि शुद्धकैवल्यमुक्तिदम् अनुग्रहान् महेशस्य भवदुःखस्य भेषजम् इति
मुनिवर्याः परमेश्वरानुग्रहात् शुद्ध कैवल्य मोक्षप्रदायक दुःख विनाशक भवौषध ज्ञानम् उद्दिश्य ब्रवीतमिति सूत महर्षिः। अस्माकं अस्यां शिवगीतायां रामाय दण्डकारण्ये पार्वतीपतिना पुरा या प्रोक्ता शिवगीताख्या गुह्यात् गुह्यतमापि सा इति। इमां गीतां भगवता शंकरेण पुरा प्रोक्ता। इमां गीतां स्कंदः सनत्कुमाराय मैडम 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 स्कंदः सनत्कुमाराय उपदिष्टवान्। सनत्कुमारः व्यासाय प्रोवाच। व्यासः अपार कृपया मह्यं बोधयामासेति शौनकादि महर्षिभ्यः सूतः कथयामासेति पूर्वोक्तश्लोकैः ज्ञायते। अपि च सूतः एवं प्रकटयति इमां गीतां ज्ञानवताम् एव उपदेष्टव्या। अन्येभ्यः यदि उपदिश्यते देवताः शपन्ति इति बादरायणोक्तमिति सूतः बादरायणेन उक्तम् इति सूतः ब्रवीति। अनन्तरं सूतः परिपृच्छति पुनः बादरायणं किमर्थम् अन्येभ्यः न देय, देवताः किमर्थं शपन्ति इति। तदा पाराशर्यः माम् उद्दिश्य एवम् उवाच। पाराशर्योऽथ मामाह यत्पृष्टं शृणुवत्सल नित्याग्निहोत्रिणो विप्राः सन्ति ये गृहमेधिनः तेजेव सर्वफलदाः सुराणां कामधेनवः भक्ष्यं भोज्यं च पेयं च यज्जदिष्टं सुपर्वणाम् अग्नौ हुतेन हविषा तत्सर्वं लभ्यते दिवि इति। अत्र देवतानाम् इच्छापूरणाय ब्रह्मज्ञानिनः मानवाः एव समर्थाः। भुवि यागादि कर्मभिः एव दिविस्थितानां देवतानाम् इच्छापूर्तिः भवति। यतो हि विप्रैः अग्नौ निक्षिप्तेन अविग्रहणेन देवाः तृप्ताः भविष्यन्तीति। तथापि देवानां सर्वेषाम् अविग्रहणेन पदार्थविषये इष्टासिद्धिः नैव भवति। अर्थात् तेषाम् आवश्यकपदार्थाः न लभन्ते। अपि च मधुरक्षीरप्रदात्री धेनुः यथा नीता भवति गृहमेधिनां दुःखदा भवति। तथैव ज्ञानवन्तः विप्राः अग्निहोत्रादि कर्म विमुखाः यदा भवन्ति तदा देवाः मानवानां ज्ञानसाधन विषये विघ्नं कुर्वन्ति। तस्मादेव सर्वेषाम् ईश्वरे भक्तिः न जायते। यदि जायते चेत् मध्ये एव विच्छिद्यते इति सूतमहर्षेः शौनकादि महर्षिभ्यः शिवभक्तिवैमुख्यं ब्रवीति। तदा शौनकादि महर्षयः पुनः एवं पृष्टवन्तः। यदि देवताः एवं विघ्नं क्रियन्ते चेत् तेषां मुक्तिः कथं भविष्यति इति। तदा सूतः एवं ब्रवीति। सूत उवाच कोटिजन्मार्जितैः पुण्यैः शिवे भक्ति प्रजायते शिवार्पणधिया कामान् परित्यज्य यथाविधि इति। सूतः देवविघ्न निवारणोऽयम् अपि च शिवे भक्तिश्च उपदिशति। तस्मादेव अनेक जन्म समुपार्जित
पुण्य विशेषेण एव शिवे भक्तिः प्रजायते। अपि च तेनैव यः मानवः कामः शिवार्पणधीया कर्म करोति तत् कर्म विशेषेण शिवानुग्रहं प्राप्य दृढसंकल्पो भवति। तत् दृढसंकल्पेन प्रभावेन च देवताः विघ्नबुद्धिं त्यक्त्वा गच्छन्ति। विघ्नबुद्धिं त्यक्त्वा गच्छन्ति। तस्मात् अनेन ज्ञायते यस्य शिवे भक्तिः दृढा वर्तते तस्य महापाप संचयोपि नश्यति। अपि च शिवम् अनादरेण असूयया वा परिहासेन वा निंदया वा यः स्तौति सः विमुच्यते। अर्थात् मोक्षं प्राप्नोति इति अर्थः। अपि च शिवभक्तिः सर्वदा सर्वकाल सर्वावस्थासु सर्वेषां सर्वतोमुखा च भक्तानां वरदा भवति। अत्र सर्वेषाम् इत्यनेन पदेन जातीय समैक्यत्वं दृश्यते। किंच शिवभक्तिरतः द्रोहबुद्ध्या युतोऽपि नियमेन शिवाय बिल्वादिकं किंचित् जलं यः समर्पयति सः सर्वं लभते। अर्थात् यः नियमेन पूजादिकं करोति सः जगत्त्रय वशंकरो भवति। यद्यशक्तः पूजादिकं कर्तुं नमस्कार प्रदक्षिणादिकं कुर्वन् कर्तव्यं। तस्मिन्नपि यद्यशक्तः मनसि एव यः चिन्तयति ईश्वरं तस्य जगत्त्रयं ददामि इति सूतः शिवभक्तिः उपदिशति, भक्तिम् उपदिशति। अर्थात् शिवाराधन विषये अशक्तोपि मानसिक भक्तिरतश्चेत् सोपि विमुच्यते, मोक्षमाप्नोति। धर्मार्थ काममोक्षाणां परं यास्यति येन वै मुनयः तत् प्रवक्ष्यामि प्रथम पाशुपताभिधम् इति। अपि च सूतमहर्षिः अस्मिन्नेव अध्यायान्ते धर्मार्थकाममोक्षप्रदायकं पाशुपतव्रताचरण विधानं ब्रवीति। अपि च विरजादीक्षां स्वीकृत्य भस्मरुद्राक्षादीन् धृत्वा वेदसाराविदं शिवनाम सहस्रकं जपन्तः युष्माकं शंकरः प्रसन्नवदनः कैवल्यं प्रदास्यति। अपि च पुरा दंडकारण्ये श्रीरामाय यद्यत् उपदिष्टं तत्सर्वमपि भवतां वक्ष्यामि सावधानतया शृणुथ इति सूतमहामुनिः शौनकादि महर्षिभ्यः शिवभक्तिम् उद्दिश्य अकथयत्। एवं प्रकारेण शिवगीतायां सूतमुनिना प्रथम अध्याये भक्तियोगः कथितत्वात् अयं भक्तियोगः अभूत्। अपि च द्वितीय अध्यायः वैराग्ययोगेन प्रतिथः। को वा वैराग्य पश्यामः। पूर्वाध्याये रामाय दंडकारण्ये यत्प्रादात् कुंभसंभवः इत्युक्तत्वात् अस्मिन् अध्याये शौनकादि महर्षयः सूतमुनिं पृष्टवन्तः। अगस्त्यः किमर्थं रामचंद्र सन्निधिम् आगतः, विरजादीक्षां तेन रामेण कथं कारयामास, अपि च तया दीक्षया रामः किम् आप्तवान्, तत्फलं किम् इत्यादयः विव्रियताम्। तदा सूतः एवं ब्रवीति। जनकसुता सीता यदा रावणेन अपहृता तद्विरहजनित दुःखेन श्रीरामः विगतनिद्रः
निराहारः दण्डकारण्ये भ्रमति लक्ष्मणेन सह प्राणानपि परित्यक्तुं तद्विषयज्ञः अगस्त्य महर्षिः श्रीरामसन्निधिम् आगत्य एवं बोधयामास। हे राजन्, किमर्थं विलपसि? अनेन पाञ्चभौतिकदेहेन किं प्रयोजनम्? अस्मिन् असारे संसारे किमस्ति? किमर्थं विषीदसि इति। अपि च भार्या का, कस्य भार्या, अपि शरीरस्य प्राधान्यम् आत्मनः नित्यत्वं बोधयामास। अर्थात् आत्मनः जन्म मरण रहितत्वम् उपदिश्य एवं ब्रवीति सूतमुनिः। यः आत्मज्ञानी भवति सः पंचभौतिक देहे दुःखं नैव आप्नोति। अस्मिन् जगति सूर्यः प्रतिदिनम् उदयते, सर्वेषां प्रियः भवति, किन्तु अस्मिन् लौकिक प्रपञ्चे स्थित चक्षुषसम्बन्ध देशः तं न स्पृशति। तथैव आत्मापि सर्वेषु हृदयेषु अंतर्व्यापी भूत्वा तिष्ठति, किन्तु तत्रस्थ दुःखम् आत्मानं न स्पृशति। अपि च देहोऽयं मलपिण्डात्मकः, जीवं त्यक्त्वा वह्निना दह्यते, शिवाद्यैः जन्तुभिः भक्ष्यते च इति। अत्र पंचभौतिक देहस्य विषये वैराग्यम् उपदिशति। तदा श्रीरामः सीता वियोगात् नैव मुक्तः, तस्मादेव पुनः पुनः पृच्छति श्रीरामः, हे मुने, देह विषये दुःखं नास्ति चेत्, अपि च आत्मानं दुःखं न स्पृशति चेत् किमर्थं मां बाधते सीता वियोग दुःखाग्निः? अस्मिन् विषये तावत् मम विश्वासो नास्ति इति। तदा अगस्त्यः एवं ब्रवीति, हे राम, शाम्भव्याः माया दुर्ज्ञया, अपि च शाम्भव्याः माया प्रकृतिरिव मायामयम् ईश्वरमिव द्वयोः संयोगः अयं प्रपञ्चः। एवं विद्धि, तस्मात् तत् ज्ञानसाधनं कष्टतमं भविष्यति। अपि च अगस्त्यः पुनरेवं ब्रवीति, मौक्तिक पात्रे रजतवत् विश्वं सर्वमपि ईश्वरव्यापकं भूत्वा शिवे प्रपञ्चः दृश्यते। तस्मात् अस्मिन् प्रपञ्चे यः कोऽपि नास्ति दुःखभाक्, तस्मात् त्वं सीतावियोग दुःखात् विरम इति पुनः वैराग्यम् उपदिशति। तथापि श्रीरामः तद्विरह भरितः पुनः पृच्छति, हे मुने, भवद्भिः यदुक्तं तत् सत्यमेव, तथापि सीतावियोगः मां बाधते। यतो हि सत्पुरुषोऽपि मद्यपानेन यथा मत्तः भवति, तथैव अहमपि सीता विषये। तस्मात् मज्जीविकाधारायाः उपायान्तरं ब्रूहि इति प्रार्थयति। एवं प्रकारेण सीता वियोग दुःख निवारणाय अस्मिन् अध्याये अगस्त्यः श्रीरामाय वैराग्यम् उपदेशयामास। तस्मादेव अयं द्वितीयोऽध्यायः वैराग्ययोगेन प्रथितः। अपि च पूर्वाध्याये सीताप्राप्तये उपायान्तरं ब्रूहि इत्युक्तत्वात् अस्मिन् तृतीय अध्याये विरजादीक्षलक्षणयोगेन अगस्त्यमहर्षिः उपदेशयामास। अगस्त्य उवाच, न गृह्णाति वचः पथ्यं
कामक्रोधादिपण्डितः पीडितः कामक्रोधादिपीडितः हितं न रोचते तस्य मुमुर्षोरिव भेषजम्। अर्थात् कामक्रोधादिभिः पीडितस्य सुभाषितैः किं प्रयोजनं? सुभाषितानि सः न गृह्णाति। तथैव मरणेच्छ रहितस्य मानवस्यापि औषधं न रोचते। तथैव तव स्थितिः अपि वर्तते इति रामाय उक्तवान् अगस्त्यः। हे राम, मायासहितेन रावण दैत्येन अपहृता सीता लंकायां स्थिता। सा सीता तव सन्निधिं कथम् आगमिष्यति? रावणस्य समीपे सर्वाः देवताः बन्धिताः एव सन्ति। अपि च వినపడుతుంది. श्रूयते वा? శ్రీయతే శ్రీయతే. सा सीता इदानीं श्रूयते। तव सन्निधिं कथम् आगमिष्यति? रावणस्य समीपे सर्वाः देवताः बन्धिताः एव सन्ति। अपि च देवताङ्गनाः चामरधारिण्यः तिष्ठन्ति। ईश्वरप्रदत्तेन वरेण गर्वितो रावणः त्रिलोकभोगी। एतादृशेन रावणेन तव कथं जयं भविष्यति इति ब्रवीति। अपि च पुनः एवं ब्रवीति अगस्त्य महर्षिः। हे राम, त्वन्तु एकाकी। रावण समीपे तु इंद्रजिन्नाम बलाढ्यः तस्य पुत्रः, कुंभकर्णाह्वयो तस्य भ्राता। देवदानवैः अजेयं लंकाख्यं दुर्गं चतुरंग सैन्यं वर्तते। एतादृशेन रावणेन तव कथं जयलक्ष्मी प्राप्तिर्भवति? अपि च यथा बालः चंद्रं करे धर्तुम् इच्छति तथैव तममपि रावण विषये काममोहेन तस्य उपरि जयं वाञ्छसि इति बोधयामास अगस्त्य महर्षिः। अगस्त्य मुनिना उक्तानि सर्वाणि वचनानि श्रुत्वा पुनः इत्थं पृच्छति श्रीरामः। श्रीराम उवाच क्षत्रियोऽहं मुनिश्रेष्ठ भार्या मे रक्षसा कृता यदि तं न विनिहन्त्याशु जीवने मेस्ति किं फलम् इति। अहं तु क्षत्रियः, मे भार्या रावणेन राक्षस अपहृता। यदि सः रावणः मम कराभ्यां न हन्यते चेत् मम जीवने किं फलम्? अतः तव तत्त्वबोधेन अस्मिन् समये मे नास्ति प्रयोजनम्। अस्मिन् सन्दर्भे नाम मम सगधर्मिणी शत्रुपक्षे स्थिता। तस्मात् अस्मिन् समये मम यदि तत्व जिज्ञासा जायते अहं पुरुषाधमो भवामि इत्युक्त्वा श्रीरामः रावणस्य वधोपायं ब्रूहि, ततः अन्यः मे गुरुः नास्ति इति प्रार्थयति। एतावता श्रीरामाय गुरुः अगस्त्यः अगस्त्य महर्षिरिति ज्ञायते। अनेन परिशीलनेन अनन्तरम् अगस्त्य महर्षिः एवं ब्रवीति। हे राम, यदि श्रूयते वा संतोष?
श्रूयते। श्रूयते स्पष्टं हे राम, यदि त्वं रावणं हन्तुम् इच्छसि पार्वतीपतिम् ईश्वरं शरणं याहि। सः यदि प्रसन्नो भवति तव इच्छापूर्तिः भविष्यति। तस्मादहं पूर्वोक्त या विरजादीक्षा वर्तते तां दीक्षां स्वीकृत्य अग्रेसर। अधुना विरजादीक्षया त्वां दीक्षयिष्यामि। तया दीक्षया मर्त्यत्वं विहाय तेजोमयो भव। ततः रणे रावणादिशत्रून् हत्वा सर्वान् कामान् अवाप्स्यसि इति अगस्त्यवचनात् सन्तुष्टो श्रीरामः महर्षये अगस्त्याय पुनः पुनः प्रणनाम। तदा सन्तुष्टो श्रीरामः पुनः एवं पृच्छति, हे मुनीन्द्र, अहं तु धन्यः दुःख निर्मुक्तश्च। एतादृश गुरोः प्रसन्नत्वात् मम प्रपञ्चे अस्मिन् किं दुर्लभम् इत्युक्तवान् श्रीरामः। अर्थात् सर्वमपि साध्यं भवति इति। अतस्त्वं विरजां दीक्षां ब्रूहि मे मुनिसत्तमा इत्युक्तत्वात् अगस्त्य महर्षिः पुनः एवं सविवरं पाशुपतव्रत विधानम् अपि च विरजादीक्षां ब्रवीति। पशून् अज्ञानिनः संसारिणः पाति रक्षतीति पशुपतिः। आनन्दात्मा सह देवः तस्य व्रतस्येति पाशुपतं व्रतं। पशुपतिना सर्वप्राप्त्यर्थं स्वप्राप्त्यर्थं प्रोक्तमिति वा पाशुपतव्रतमिति। पाशुपतशब्दस्य अपि च व्रतशब्दस्य च निर्वचनं दृश्यते शिवगीताभाष्ये। अधुना व्रताचरणाय कालनिर्णयः करोति। इदं पाशुपतव्रतं शुक्लपक्षे अष्टमी तिथौ अथवा चतुर्दश्याम् आर्द्रानक्षत्रे सोमवारे समारंभं कृत्वा यः व्रती वर्तते तस्यैव शाखया अग्निं प्रतिष्ठाप्य भस्म रुद्राक्षधारी भूत्वा विरजामन्त्रैः हवनं कुर्यात् इति रामाय बोधयामास। अत्र विरजामन्त्राः के, कति विरजामन्त्राः इत्यस्मिन् विषये पश्यामः। एते विरजामन्त्राः यजुर्वेदे आरण्यकभागे नारायण उपनिषदि दृश्यन्ते। एते मन्त्राः 25 संख्याकाः सन्ति। एतेषां विरजामन्त्राणां प्राशस्त्यम् अपि च हवनप्राधान्यं च भट्टीय स्मार्त प्रयोग दीपिकायां दृश्यते। तिलैः श्वेततण्डुल चूर्णमिश्रितैः द्रव्यैः पक्ष्यमाणैः 25 विरजामन्त्रैः जुहुयात्। अपि च अस्मिन्नेव ग्रन्थे सूत्रान्तरे अत्र विरजाहोम प्रक्रिया तावत् अनावश्यकमिति कैश्चित् प्रयोगकर्तृभिः निश्चिता। तथापि बहुभिः संप्रदायवेतृभिः अवश्यानुष्ठाने दर्शितत्वात् एतैः मन्त्रैः अवश्यं होतव्यमिति निश्चीयते। यथा वैश्वदेव प्रकरणे कूष्माण्डादीनां प्रामुख्यता अस्ति, तथैव अत्रापि विरजाहोम प्रकरणे पाप परिहारार्थं प्रामुख्यतां संभाव्य नित्य ब्रह्मयज्ञ विरजाहोमं कर्तव्यमिति निष्कर्षेण कथ्यते। तस्मात्
अर्थात पापरहितः पुण्यबल प्राप्तये एभिः विरजामन्त्रैः हवनं कर्तव्यम्। अपि च एभिः मन्त्रैः मानव मरणानन्तरम् अपि च एभिः मन्त्रैः हवनं क्रियते। एतावता शुभाशुभकर्मसु एतेषां मन्त्राणाम् आवश्यकता दृश्यते। अपि च अस्मिन्नेव ग्रन्थे विरजा हवनार्थं संकल्पः इत्थं क्रियते। समस्त पापक्षयद्वारा आयुर्वर्चो यशो बलाभिवृद्ध्यर्थं विरजा होमं करिष्ये। अर्थात एभिः मंत्रैः यदि हवनं क्रियते आयुर्वृद्धिः वर्चोवृद्धिः यशो अभिवृद्धिश्च मानसिक शारीरिक बलाभिवृद्धिश्च जायते। तस्मादेव श्रीरामः अगस्त्य महामुनिः वचनानुसारेण एभिः विरजामन्त्रैः हवनं कृत्वा तद्गत भस्म आदाय शरीरम् उपलिप्य पाशुपतव्रतं समाचरेत् इति ज्ञायते। अनेन परिशीलनेन तिलाञ्जुहोमि सरसागुं सपिष्टान् गान्धार मम चित्तेरमन्तु स्वाहा श्रिया इदं न मम। अनेन मन्त्रेण तिलाहुतिम् अपि च श्वेततण्डुलचूर्णेन च आहुतिं दद्यात्। अनेन मन्त्रेण गान्धारदेवताः मम चित्ते सर्वदा वसन्तीति ज्ञायते। एवं प्रकारेण इमे मन्त्राः 25 मन्त्राः सन्ति। प्राणापानव्यानोदान समानामे शुद्धन्तां ज्योतिरहं विरजाभिपाप्म भूयास गुस्वाहा प्राणादिभ्यो देवताभ्य इदं न मम। अर्थात् अत्र पंचप्राणानां शुद्ध्यर्थम् अनेन मन्त्रेण प्रयोगः दृश्यते। मन्त्रान्ते इदं न मम इत्यपि दृश्यते। अर्थात् येन मन्त्रेण अग्नये यद्द्रव्येण सर्वाज्यमिश्रितेन आहुतिः दीयते तद्द्रव्यं न मम, इतः परं मम न भवति। देवता उद्देश्येन द्रव्यत्यागः यागः इति खलु। तस्मादेव देवता उद्देश्येन इत्थं करोति श्रीरामचन्द्रः। अर्थात् अत्र क्रमशः सर्वेषाम् अवयवानां शुद्धिः भवति इति ज्ञायते। अपि च त्वगादि अधिष्ठान देवता प्रीत्यर्थं विरजा मंत्रैः हवनम् अत्यन्तम् आवश्यकम्। मंत्रेण किंच शिरः प्राणि पाणि पाद पार्श्व पृष्ठ उदर जंघ पायवौ मे शुद्ध्यन्ताम् इति एतेषां मंत्राणाम् अत्र यदि हवनं क्रियते अत्र उक्तानाम् अवयवानां शुद्ध्यर्थं प्रयोगः एवं विद्यते। अनन्तरं पृथिव्यादि पंचमहाभूतानां शरीरशुद्ध्यर्थं प्रार्थनारूपप्रयोगः अधस्तनैः मन्त्रैः दृश्यते। पृथिव्यापस्तेजो वायुराकाशामे शुद्ध्यन्तां ज्योतिरहं विरजाभिपाप्म भूयास गुस्वाहा इति च। एवं प्रकारेण अधुना अंतरिन्द्रियाणाम् आत्मादीनां देवतानाम् उद्दिश्य प्रयोगः अस्ति। एतावता सर्वेषां शुद्धिः भवति एभिः मंत्रैः यदि हवनं क्रियते। अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमय आत्ममय आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजाभिपाप्म भूयास गुस्वाहा आत्मादिभ्यो देवताभ्य इदं न मम। अनेन मंत्रेण शरीरस्य अंतस्थित अन्नमयादि पंचकोश शुद्धिर्भवति इति ज्ञायते। एभिः 25 विरजामन्त्रैः पंच ज्ञानेन्द्रिय कर्मेन्द्रिय आत्मादीनां पंचकोशादीनां
अपि शुद्धिः भवति, अपि च पाप प्रक्षालनं भवति, पुण्यफलप्राप्तिश्च भवति। तस्मादेव एतेषां 25 विरजामन्त्राणाम् अत्यन्तप्राधान्यं वरीवर्ति। तस्मादेव श्रीरामः 25 विरजामन्त्रैः हवनं कृत्वा हवनात् आगतात् भस्म गृहीत्वा स्वात्मनि अग्निम् आरोप्य सर्वाङ्गेषु भस्मलेपनं कृत्वा पाशुपतव्रताचरणं कृतवान्। तेनैव पाशुपतव्रतेन ईश्वरदर्शनप्राप्तिर्भवति इति उक्तवान् अगस्त्यमहर्षिः श्रीरामाय। अपि च याते अग्नीति मन्त्रतः भस्म आदाय इत्युक्तत्वात् याते अग्निः अग्नेयज्ञीय तनूः इत्यादयः मन्त्राः जाबालोपनिषदि दृश्यन्ते। शिवगीत भाष्याधारेण अपि च अग्निरित्याद्यैः मन्त्रैः अग्निरिति भस्म, वायुरिति भस्म, जलमिति भस्म, स्थलमिति भस्म, व्योमेति भस्म, सर्वगुं भवायुधगुं भस्म, वाङ्मन इत्येतानि चक्षुगुंशकरणानि भस्मानि। अयं सम्पूर्णमन्त्रः। अस्य मन्त्रस्य विनियोगस्तु भस्मधारणे उपयुज्यते। अस्मिन् अध्यायान्ते अगस्त्यमुनिः एवं ब्रवीति, हे श्रीराम, एवं प्रकारेण त्वया दीक्षां स्वीकृत्य पाशुपत अस्त्राय शिवनाम सहस्र जपं कुर्वन्नु पार्वतीपतिं शरणं याहि इति अगस्त्यः संपूर्ण विरजादीक्षां पाशुपत व्रत विधानं च सम्यक् उपदिष्टवान्। अनन्तरं चतुर्थ अध्याये अगस्त्य महर्षिः शिव प्रादुर्भाव योगम् उपदिशति श्रीरामाय। विरजादीक्षां पाशुपत व्रतं च सम्यक् उपदिश्य अस्मिन् अध्याये स्वनिजाश्रमं गतवान् अगस्त्यः। अनन्तरं सूतमहर्षिः अस्मिन् अध्याये शिव प्रादुर्भाव विषयः कथयति। अगस्त्य महर्षेः गमनानन्तरं श्रीरामः पूर्वोक्त दीक्षां समारभते। पवित्र क्षेत्रे रामगिर्याख्य पवित्र क्षेत्रे गोदावरी नदी तीरे शिवलिंगं स्थापयित्वा रुद्राक्षान् धृत्वा गौतमी जलैः ईश्वरम् अभिषिच्य वन्य फलपुष्पैः अभ्यर्च्य शिवनाम सहस्र जपं कुर्वन्नु एकस्मिन् मासि फलाहारः, एकस्मिन् मासि पर्णाशनः, अन्यस्मिन् मासि जलेनेव पुनः अन्यस्मिन् मासि पवनाशनो भूत्वा महेश्वर ध्यानं करोति। मासमेकं फलाहारो मासं पर्णाशनस्ततः मासमेकं जलाहारो मासंच पवनाशनः इति। एतस्मिन्नन्तरे श्रीरामस्य पुरतः महातेजः आविर्भूतः। श्रीरामः सर्वत्र द्रष्टुम् अशक्तः। तस्मात् कारणात् अन्धीकृतो रामः दानवमायेव विचिन्त्य तत्समीपे स्थितानां सर्वेषाम् अस्त्राणां प्रयोगः कृतवान्। सर्वोऽपि अस्त्राः तेजसि विलीनाः अभवन्। एतस्मिन्नन्तरे श्रीरामस्य धनुरपि कराच्युतो दग्धो अभवत्। अनन्तरं तत्र स्थितो लक्ष्मणो भीत्वा भुवि अपतत्। अपि च श्रीरामः शिवं साष्टांग नमस्कृत्य पुनः पुनः शिवनाम सहस्र जपं कुर्वन् आस्ते। एतस्मिन्नन्तरे महान् शब्दः आसीत्। अनन्तरम् उन्मीलिताक्षणोः श्रीरामः सर्वालंकार संयुक्तं
क्षीरसमुद्रात् आगतं श्वेतप्रभायुक्तं मरकतवर्ण शृंगयुक्तं वृषभम् अपश्यत्। अनन्तरम् एतादृशे वृषभे समासीनं शुद्धस्फटिकविग्रहं व्याघ्रचर्माम्बरधरम् उपवीत समायुक्तं त्रिलोचनम् ईश्वरम् अपि च तत्रैव समासीनां पूर्णेन्दुनिभाननां मरकतप्रभां सच्चिदानन्दपूर्णां जगन्मातरं पार्वतीं च रघुनन्दनः दर्शयामास। अपि च ईश्वरस्य अग्रे स्थितं रुद्राध्यायं जपन्तं जनार्दनं च अपश्यत्। रामः अयं च रुद्राध्यायः अपश्यत् रामः अयं च रुद्राध्यायः यजुर्वेदे दुष्यते सर्वैरपि ज्ञायते। अपि च श्वेताश्वतरोपनिषत् मंत्रान् कैवल्योपनिषत् मंत्रान् ईश्वरं जपन्तं नन्दिनम् अपश्यत् श्रीरामः। अपि च अथर्व शिरो मंत्रैः ईश्वरं जपन्तं मुनिमण्डलमपि ददर्श। एते मंत्राः यजुर्वेदीय उपनिषत्सु दृश्यन्ते। अपि च श्वेताश्वेतरोपनिषदात् मंत्राः अपि यजुर्वेदे दृश्यन्ते। अस्मिन् उपनिषदि ब्रह्मवादिनः किं वदन्ति, तत्र कारणं किं, ब्रह्म कथं सञ्जातः, कुतः सञ्जातः इत्यादयः विषयाः उपलभ्यन्ते। अपि च कैवल्योपनिषत् पाठान् इत्युक्तत्वात् अयं च उपनिषदात् यजुर्वेदीय उपनिषदि एव दृश्यते। अस्मिन् उपनिषदि रहस्यादिरहस्य ब्रह्मविद्या अस्ति। एवं प्रकारेण विविधैः मंत्रैः ईश्वरं जपन्तं सर्वदेव गणम् अपश्यत् श्रीरामः। अनन्तरं पंचाक्षरी जपासक्तान् सिद्ध विद्याचरणादिकान् श्रीरामः ददर्श। अयं च पंचाक्षरी मंत्रः यजुर्वेद मध्ये मणिरिव राराजते। अपि च नृत्यन्तः रंभादि अप्सरगणान् अपश्यत् श्रीरामः। एवं प्रकारेण शिवगीतायां चतुर्थाध्याये श्रीरामः शिवं ददर्श। तस्मात् शिव प्रादुर्भाव योगः समाप्तः। तदनु पंचमाध्याये रामवरप्रदान योगः। श्रीरामाय भगवान् शिवः पाशुपत प्रदानं करोति, पाशुपत अस्त्र प्रदानं करोति। तस्मात् वरप्रदान योगेन प्रस्थितोऽयं पंचमोऽध्यायः। पूर्व अध्याये श्रीरामः ईश्वर देवसभां दृष्ट्वा आनन्दम् आप्नोत्। महेश्वरं पुनः पुनः नमस्कारं पुनः पुनः परमेश्वरं प्रार्थयित्वा एवं पृच्छति, अधुना एकस्मिन् दिव्यात् हिरण्मयात् तुरंगगणसंयुतात् नानावाद्य समन्वितात् वृषभ ध्वजांकितात् रथात् अंबया सहित ईश्वरः उत्तीर्य पटतल्पे समाविशत्। तस्मिन् आनंदमये स्थले समये च स्थितो ईश्वरः प्रदृष्टः। अनन्तरम् ईश्वरमेव प्रणमन्तं श्रीरामम् उत्थाय स्वदिव्ये रथे उपवेश्य स्वकमण्डलुजलैः प्रथमतः ईश्वरः आचम्य रामायापि आचमनं दत्त्वा स्वाङ्के उपानयत्। अपि च तस्मै रामाय महापाशुपतं नाम दिव्यम् अस्त्रं धनुश्च तूणीरमक्षयञ्च प्रददौ। भगवान् ईश्वरः श्रीरामाय। अनन्तरं भगवान् शिवः यत् अस्त्रं दत्तवान् तदस्त्र प्रयोग विवरणं करोति। अपि च हे राजन् राम, इदं पाशुपतास्त्रं जगन्नाशकरम् उग्रसंबन्धिश्च उग्ररूपश्च, तस्मात् अनेन अस्त्रेण
सामान्ययुद्धेषु प्रयोगः न कर्तव्यम् अपि च अस्य अस्त्रस्य प्रत्यस्त्रं नास्ति प्राणापायविषये एव प्रयोक्तव्यम् इति उपदेशयामास। अनन्तरं भगवान् शिवः सर्वान् देवान् दिक्पालकान् आहूय युष्माकं सर्वाणि अस्त्राणि ददन्त्विति उक्तवान्। सर्वेपि देवाः स्वीयानि अस्त्राणि रामाय दददुः। एतावता तुष्टो श्रीरामः एवं पृच्छति, भगवन् मानुषैरेव नोल्लङ्घ्यो लवणाम्बुधिः तत्र लङ्काभिदं दुर्जयं देवदानवैः अनेकमाया संयुक्तो बुद्धिमन्तोऽग्निहोत्रिणः कथमेकाकिना जेयः मया भ्रात्रा च संयुगे इति। मानवैः लावणिकसमुद्रं किम् अभवत् संतोष? संतोष किम् अभवत्? दूरवाणी करोमि सडन्ली कट। स्विच ऑफ yes okay. किं प्रचलति संतोष? फोन చేశాను సార్, అది అన్ఎక్స్పెక్టెడ్లీ కట్ అయిపోయిందట. Hmm.